सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपापवृन्दम् वाराणसीनाथ मनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये। नमो नमः मम मित्रेभ्यः। अहं सर्वेषां प्रिया शोमा कथयामि। अहम् आगच्छामि एकं सुन्दरं शिवस्य मन्दिरं। बहु सुन्दरं, सर्वे पश्यन्तु। कुत्र अस्ति एतत् मन्दिरं? सर्वे वदन्तु। अस्तु, अहं वदामि। एतत् मन्दिरमस्ति रायगञ्ज् इति स्थाने। बहु सुन्दरं मन्दिरमस्ति। श्वः शिवरात्रिः अस्ति, तर्हि अद्य अहम् एकं मन्दिरं पश्यामि, मह्यं बहु रोचते।